ఏంటి అక్కడ ఫోటోస్ ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణ్వన్నోతిభిः सीदसादनम्. श्रीमन्महागणाधिपतये नमः. प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु. आनो दिवो बृहतः पर्वतादा सरस्वती यजतागन्तु यज्ञम्. हवं देवी जुजुषाणा घृताची शग्मान्नो वाचमुशती शृणोतु. वाग्देव्यै नमः. अविद्यामूलनाशिन्ये विद्यावयवशोभिनी सर्वविद्याप्रदायिन्ये मूकाम्बायै नमो नमः. प्रार्थयामि नमस्करोमि. ॐ ब्रह्मणे ब्राह्मणमालभते क्षत्राय राजन्यम् मरुद्भ्यो वैश्यं तपसे शूद्रं तमसे तस्करं नारकाय वीरहणं पाप्मने क्लीबम् आक्रयाय योगों कामाय बुग्गुश्चरोम् अधिकृष्टाय मागधं गीताय सूतं नृत्ताय शैलूषम् धर्माय सभाचरं नर्माय रेभं नरिष्ठायै विमलम् असायकारिम् आनन्दाय स्त्रीशखं प्रमुदे कुमारी पुत्रं मेधायै रथकारं धैर्याय तक्षाणं श्रमाय कौलालं माययै कार्मारं रूपाय मणिकारं शुभे वपं शरव्याया इषुकारं हेत्यै धन्वकारं कर्मणेज्याकारं इष्टाय रज्जुसर्गं मृत्यवे मृगजुम् अन्तकाय श्वनितं सन्धजे जारं गेहायोपपतिं निरृत्यै परिवित्तम् आर्त्रै पविविधानम् आराध्ये दुषुपतिं पवित्राय भिषजं प्रज्ञानाय नक्षत्रदर्शं निष्कृत्ये वेशस्कारीं बलायोपदां वर्णायानूरुधं नदेभ्यः पोञ्जिष्टं वृक्षिकाभ्यो नैषादं पुरुषव्याघ्राय दुर्मदं प्रयुध्य उन्मत्तं गन्धर्वाप्सराभ्यो व्रात्यं सर्पदेव जनेभ्यो प्रतिपदम् अवेभ्यः कितवं यर्यताया अकितवं पिशाचेभ्यो विदलकारं यातु धानेभ्यः कण्टककारम् उत्सादेभ्यः कुब्जं प्रमुदे वामनं द्वार्भ्यः स्वामं स्वप्नायान्धम् अधर्माय बधिरं
संज्ञानाय स्मरकारी प्रकामोऽध्यायोपसदम् आशिक्षायै प्रश्निनम् उपशिक्षाया अभिप्रश्निनम् मर्यादायै प्रश्नविभागम् वृत्त्यैस्तेन हृदयम् वैरहत्याय पिशुनम् विवृत्यै क्षत्तारम् औपद्रष्टाय सङ्ग्रहीतारम् बलायानुचरम् भूम्ने परिष्कन्दम् प्रियाय प्रियवादिनम् हरिष्या अश्वसादम् मेधाय वासः पल्पूलीम् प्रकायामरजयित्रीम् भार्येदार्वाहारम् प्रभाय आग्नेन्धम् नाकस्य पृष्ठायाभिषेक्तारम् ब्रध्नस्य विष्टपाय पात्रनिर्णेगम् देवलोकाय परिवेशितारम् मनुष्यलोकाय प्रकरितारम् सर्वेभ्यो लोकेभ्य उपसेक्तारम् आवर्त्यैवदायोपमन्वतीतारम् सुवर्गाय लोकाय भागदुघम् वरशिष्ठाय नाकाय परिवेष्टारम् अर्मेभ्यो अस्तिपम् जवायाश्वपम् पुष्ट्यै गोपालम् तेजसे जपालम् वीर्याया विपालम् इरायै कीनाशम् कीलालाय सुराकारम् भद्राय गृहपम् श्रेयसे वित्वधम् अध्यक्षायानुक्षत्तारम् मन्यवेयस्तापम् क्रोधाय निरसम् शोकायाभिसरम् उत्कूलविकूलाभ्यान्त्रिस्थिनम् योगाय योक्तारम् क्षेमाय विमोक्तारम् उपक्षेमानस्कृतम् शीलायाञ्जनीकारम् निरृत्यैकोशकारीम् यमाजसूम् यम्येयमसूम् अथर्वभ्यो वतोकाम् संवत्सराय पर्यारिणीम् परिवत्सराय विजाताम् इदुवत्सराय पस्करिम् इदुवत्सराय रेत्वरीम् वत्सराय विसर्जराम् संवत्सराय बलिग्नीम् वनाय वनपम् अन्यतोरन्याय दावम् सरोभ्यो धैवरम् वैशान्ताभ्यो दाशम् उपस्थावरेभ्यो वैन्दम् नड्वलाभ्यः शोष्ठयम् पार्याया कैवर्त्यम् अवार्याया मार्गारम् तीर्थेभ्य आन्दम् विषमेभ्यो मैनालम् स्वनेभ्यः पर्णकम् गुहाभ्यः किरातम् सानुभ्यो जम्भकम् पर्वतेभ्यः किम् पूरुषम् प्रतिश्रुत्काय ऋतुलम् घोषाय भषम् अन्ताय बहुवादिनम् अनन्ताय मूकम् महसे वीणावादम् क्रोशाय तूणवध्मम् आक्रन्दाय दुन्दुभ्याघातम् अवरस्पराय शङ्कध्मम् ऋभुभ्यजिन्वस्वासन्धायम् साध्येभ्यश्चर्मम्नम् बीभत्सायै पोल्कसम् भूत्यै जागरणम् अभूत्यै स्वपनम् तुलायै वाणिजम् वर्णाय हिरण्यकारम् विश्वेभ्यो देवेभ्यः सिद्ध्मलम् पश्चाद्दोषाग्लावम् ऋत्यै जनवादिनम् वृद्ध्या अपगल्भम् सगुंशराय प्रच्छिदम् असाय पुग्गुष्टलोमालभते वीणावादम् गणकम् गीताय यादशेषावल्याम् नर्माय भद्रवती तूणवध्मम् ग्रामण्यम् प्राणिसङ्गातम् नृत्ताय मोदायानुकोशकम् आनन्दाय तलवम् अक्षराजाय कितवम् कृताय सभाविनम् प्रेताय आदिनवदर्शनम् द्वापराय बहिःसदम् कलये सभास्थानम् दुष्कृताय चरकाचार्यम् अध्वने ब्रह्मचारिणम् पिशाचेभ्यः शैलगम् पीपसायै गोव्यच्छम् निरृत्यै गोघातम् शुधे गोवकर्तुम् शुतृष्णाभ्याम् तम् योगाम् विकृन्तम् आगुसगुम् भिक्षमाणा उपतिष्ठते भूम्ये पीठसर्पिणमालभते आग्नजे गुंसलम् वाजवे चाण्डालम् अन्तरिक्षाय गुंशनर्तिनम्
दिवे चलतिं सूर्याय हर्यक्षं चन्द्रमसे मिर्मिरं नक्षत्रेभ्यः कीलासम् अह्ने शुक्लं पिङ्गलं रात्रियै कृष्णं पिङ्गाक्षं वाचे पुरुषमालभते प्राणमपानं व्यानमुदानगुं समानं तान् वाजवे सूर्याय चक्षुरालभते मनसश्चन्द्रमसे दिग्भ्यः श्रोत्रं प्रजापतये पुरुषम् अथैतानूर्वेभ्यः आलपते अतिह्रस्वमतिदीर्घम् अतिकृशमत्यलगुंसलम् अतिशुक्लमतिकृष्णम् अतिश्लक्ष्णमतिलोमशम् अतिकिरीटमतिदन्तुरम् अतिमिर्मिरमतिमेमिषम् आसायै जामिं प्रतीक्षायै कुमारीम् पवमानस्ववर्जनः पवित्रेण वितर्षणिः यः पूता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आजवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यते अग्ने क्रत्वा क्रतो गुम्रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागात् यस्यै भक्त्वे स्तनवो वीतपृष्ठाः तया मदं तस्सधमाद्येषु वयग्स्यामपतजोरजीणां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेन शिरोमयो भूः द्यावा पृथिवी वयसापयोभिः ऋतावरी जग्निजे मा पुनीतान् बृहद्भिः सवितस्त्रिभिः वरशिष्ठैर्देवमन्वभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृतगुं रसं सर्वगुं सपूतमश्नाति स्वतितं नातरिष्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतगुं रसं तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधूदकं पावमानी स्वस्य जनीः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगुं हितं पावमानीर्दिशन्तु नः इमल्लोकमथो अमुं कामान् समर्दयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्य जनीः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगुं हितं तेन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगुं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमः स्वस्त्या वरुणः समीच्या यमो राजा प्रवृणाभिः पुनातु मा जातवेदामूर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतजे दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो देवा सूर्यस्य रश्मिषु येषामप्सु सदः कृतं तेभ्यः सर्पेभ्यो नमः या इषवो यातु धानानां ये वा वनस्पति गुम्रनो ये वा वटेषु शेरते तेभ्यः सर्पेभ्यो नमः इदुगुं सर्पेभ्यो हविरस्तु दुष्टम् आश्रेषा येषामनुयन्ति चेतः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमागमिष्ठाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति
येषामाश्रेषा अनुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जुहोमि भुजङ्गेशाय विद्महे चक्षुश्रवणाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं देवमक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वन्नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यच्च किञ्चिज्जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोशप्रतीकाशगुं हृदयं चाप्यथोमुखम् अधो निष्ट्यावितस्यान्तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् संततगुं शिलाभिस्तुलम्बत्याकोशसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चरविश्वतो मुखः सोऽग्रभुग्विभजं तिष्ठन्नाहारमधरः कविः तिर्यगोर्ध्वमधः शाजीरश्मयस्तस्य सन्तता सन्तापयति स्त्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो जदमध्यस्ताद्विद्युल्लेखे भास्वरा नीवारशोकवत्तन्वी पीताभास्वत्यणोपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्रः सोऽक्षरः परमस्पराट् ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भाविभर्म्यहमिन्द्राग्नी अहमश्विनो भा अहं सोममाहनसं बिभर्म्यहन्तष्टारमुतपोषणं भगम् अहं ददामि द्रविणं हविष्मते सुप्राव्ये ये यजमानाय सुङ्गते अहं राष्ट्रे सङ्गमने वसूनां चिकितुषे प्रथमा यज्ञानाम् ताम् आदेवा व्यदधुः पुरुत्रा भूरिस्थात्रां भूर्या आवेशयन्तीम् मयासो अन्नमत्तिजो विपश्यति यः प्राणिति य ईं शृणोत्युक्तम्
अमन्तवो मां त उपक्षियन्ति श्रुधि श्रुतश्रद्धिमन्ते वदामि अहमेव स्वयमिदं वदामि दुष्टं देवेभिरुतमानुषेभिः यं कामयेतं तमुग्रं कृणोमि तं ब्रह्मानन्तं ऋषिन्तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषेशरवेहं तवाउ अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेशा अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वा अन्तः समुद्रे ततो वितिष्ठे भुवनान् विश्वोतामों जामर्ष्मणोपस्पृशामि अहमेव वात इव प्रवाम्यारभवाना भुवनानि विश्वा परो दिवा पर एना पृथिव्यै तावती महिता सम्बभूव ॐ शान्तिः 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 हरिः ॐ जगदम्बार्पणमस्तु।